दशमस्कन्धः अथ चतुश्चत्वारिंशोऽध्यायः 44th chapter first श्लोक श्रीशुक उवाच एवं चर्चितसङ्कल्पः मधुसूदनः चानूरम् रोहिणी सुतः श्रीशुक उवाच एवं तच्चित्तसङ्कल्पः भगवान् मधुसूदनः आससादासजानूरम् मुष्टिकं रोहिणीसुतः मस्तयोर्बद्ध्वा पद्भ्यामेव च पादयोः विचकर्षतुः अन्योन्यम् जिगीषया नैव जानुने कृष्णोः असोरस्तौ अभिजग्नतुः परिभ्रामण विक्षेप परिरम्भावपातनैः उत्सर्पणापसर्पणैश्च अन्योन्यं प्रत्यरुन्धता उद्दीपनैः उन्नयनैः स्थापनैरपि परस्परं जिगीषन्तौ क्रतुरात्मनः परस्परं जिगीषन्तौ अपचक्रतुरात्मनः बलवद्युद्धम् तद्बलाबलवद्युद्धम् सर्वयोषितः ऊचुः परस्परं राजन् अनुकम्पावरूथशः महानयं बदा धर्म
राजसभासदा तेषां राजसभासदा तेषां राजसभासदा केवलाबलवद्युद्धम् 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 अन्विच्छन्ति पश्यतः राज्ञः अन्विच्छन्ति पश्यतः राज्ञः अन्विच्छन्ति पश्यतः महानयं वदा धर्म तेषां राजसभासदा केवलाबलवद्युद्धम् राज्ञः अन्विच्छन्ति पश्यतः वज्रसार सर्वाङ्गम् वज्रसार सर्वाङ्गो वज्रसार सर्वाङ्गो शैलेन्द्र सन्निभौ शैलेन्द्र सन्निभो मल्लो शैलेन्द्र सन्निभो अति सुकुमाराङ्गौ अति सुकुमाराङ्गो अति सुकुमाराङ्गो किशोरो नाप्त यौवनौ किशोरो नाप्त यौवनौ किशोरो नाप्त यौवनौ कवज्रसार सर्वाङ्गो मल्लौ शैलेन्द्र सन्निभो क्वच अति सुकुमाराङ्गो किशोरो नाप्त यौवनौ व्यतिक्रमो ह्यस्य धर्मव्यतिक्रमो यस्य धर्मव्यतिक्रमो यस्य यस्य ध्रुवं भवेत् समाजस्य ध्रुवं भवेत् समाजस्य ध्रुवं भवेत् धर्मस्तमुत्तिष्ठेत् यत्र धर्मस्तमुत्तिष्ठेत् यत्र धर्मस्तमुत्तिष्ठेत् निश्चेयं तत्र कर्हिचित् स्थेयं तत्र कर्हिचित् स्थेयं तत्र कर्हिचित् धर्मव्यतिक्रमो यस्य समाजस्य ध्रुवं भवेत् यत्र धर्मस्तमुत्तिष्ठेत् स्थेयं तत्र कर्हिचित् प्रविशेत् प्राज्ञः सभां प्रविशेत् प्राज्ञः सभां प्रविशेत् प्राज्ञः दोषाननुस्मरन् सभ्यदोषाननुस्मरन् सभ्यदोषाननुस्मरन् ब्रुवन् विब्रुवन्नज्ञः अब्रुवन् विब्रुवन्नज्ञः अब्रुवन् विब्रुवन्नज्ञः विषमश्नुते विषमश्नुते नरत्युर्विषमश्नुते सभां प्रविशेत् प्राज्ञः सभ्यदोषाननुस्मरन् अब्रुवन् विब्रुवन्नज्ञः नरत्युर्विषमश्नुते शत्रुमभितः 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 तस्य वदनाम्बुजम् कृष्णस्य वदनाम्बुजम् कृष्णस्य वदनाम्बुजम् वीक्ष्यतां श्रमवायुक्तम् ईक्षतां श्रमवायुक्तम् ईक्षतां श्रमवायुक्तम् पद्मकोशमिवाम्बुभिः पद्मकोशमिवाम्बुभिः परिततः शत्रुमभितः कृष्णस्य वदनाम्बुजम् ईक्षतां श्रमवायुक्तम् पद्मकोशमिवाम्बुभिः न पश्यत रामस्य किं न पश्यत रामस्य आताम्रलोचनम् मुखमाताम्रलोचनम् मुखमाताम्रलोचनम् स्थितं प्रति सामर्शम् मुष्टिकं प्रति सामर्शम् मुष्टिकं प्रति सामर्शम् रम्भशोभितम् हासतं ब्रह्मशोभितम् हासतं ब्रह्मशोभितम् किं न पश्यत रामस्य मुखमाताम्रलोचनम् मुष्टिकं प्रति सामर्शम् हासतं ब्रह्मशोभितम् पुण्यावदव्रजभुवो यदयं नृलिङ्गगूढः पुराणपुरुषवनचित्रमाल्यः यावदप्रजभुवो यदयं नृलिङ्गगूढः पुराणपुरुषो वनचित्रमाल्यः पुण्यावदप्रजभुवो यदयं नृलिङ्गगूढः पुराणपुरुषो वनचित्रमाल्यः पालयन् सह बलक्वनयंश्च वेणुम् पालयन् सह बलक्वनयंश्च वेणुम् पालयन् सह बलक्वनयंश्च वेणुम् क्रीडयाञ्चति गिरित्ररमार्चिताङ्घ्रिः क्रीडयाञ्चति गिरित्ररमार्चिताङ्घ्रिः
गिरिधरमार्चिताङ्घ्रिः पुण्यावदम्नयतो यदरं मृणङ्गगूढापुराणपुरुषो वनचित्रमाल्यः गापालयन् साबलक्वलयं च वेणुं गोप्यः तपक्किमचरन्यदमुष्य रूपम् तपक्किमचरं यदमुष्यरूपम् लावण्यसारमसमूर्ध्वमनन्यसिद्धम् हृद्भिः पिबन्ति अनुसवाभिनवम् दुरापम् एकान्तधाम यशसः श्रिय ऐश्वरस्य गोप्यः तपक्किमचरं यदमुष्यरूपम् लावण्यसारमसमूर्ध्वमनन्यसिद्धम् हृद्भिः पिबन्ति अनुसाभिनं दुरापम् एकान्तधाम यशसः श्रिय ऐश्वरस्य दोहने अवहनने मतनोपलेप प्रेङ्किङ्कनादो दोहने वहनने मथनोपलेप प्रेङ्क्येन्द्रनादो देहने वहनने मथनोपलेप प्रेङ्क्येन्द्रनादो गायन्ति चैनमनुरक्तधियोश्रुकण्ठ्यः गायन्ति चैनमनुरक्तधियोश्रुकण्ठ्यः धन्याव्रजस्त्रिय उरुक्रमचित्तयानाः यादोहने वहनने मथनोपलेप प्रेङ्क्येन्द्रनादो गायन्ति चैनमनुरक्तधियोश्रुकण्ठ्यः धन्याव्रजस्त्रिय उरुक्रमचित्तयानाः प्रातर्व्रजाद्रजत आविशतश्च सायम् प्रातर्व्रजाद्रजत आविशतश्च सायम् समं त्वनयतोऽस्य निशम्य वेणुम् गोभिः समं त्वनयतोऽस्य निशम्य वेणुम् गम्यदूर्णमबलापति भूरि पुण्याः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमानासु योगेश्वरो हरिः पुत्रं हन्तुं मनश्चक्रे भगवान् भरतर्षभ स्त्रीगिरः सुत्वा स्नेहसु चातुरौ पितरौ अन्वतप्येताम् पुत्रयोः अबुधौ बलम् सभया स्त्रीगिरः श्रुत्वा पुत्रस्नेहसु चातुरौ
अन्वतप्येताम् पुत्रयोरुभौ फलम् तैस्तैर्युद्धविधिभिः विविधै अच्युतेतरो विविधाते यथान्योन्यम् तथैव बलमुष्टिकौ भगवद्गात्र निष्पातैः निष्पेषनिष्ठुरैः चाणूरः भज्यमानाङ्गो वीर्यानिमवापः कृष्णेन वेग उत्पत्य कृत्यकरावुभौ भगवन्तं वासुदेवम् क्रुद्धः वक्षस्य बाधत तत्प्रहारेण हतैव द्विपः मनोः निगृह्य चानूरम् ओषो भ्रामयन् हरिः पृष्ठे पोतयामास क्षीण जीवितम् कल्पकेशस्रग इन्द्रध्वज इवापतत् तथैव मुष्टिकः पूर्वम् विहतेन वै बलभद्रेण बलिना बलेनाभिहतो वृषम् तथैव मुष्टिकः पूर्वम् समुष्ट्याभिहतेन वै बलभद्रेण बलिना बलेनाभिहतो भृशम् प्रवेपितस्य रुधिरम् उद्वमन्मुखतोर्दितः यपुष्पपातोर्व्युपस्थे
हत इवाङ्घ्रिपः रुधिरम् उर्ध्वमन्मुखतोर्वितः यशः पपातो विपस्थे